ಶ್ರೀ ವೆಂಕಟೇಶಾಯ ನಮಃ. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಸುಪ್ರಭಾತವು ವಿಷ್ಣು ಸಹಸ್ರನಾಮದಷ್ಟೇ ಪವಿತ್ರವಾದ ಮತ್ತು ಮಹತ್ವಪೂರ್ಣವಾದ ಸ್ತೋತ್ರವಾಗಿದೆ. ಸುಪ್ರಭಾತ ಎಂದರೆ ಮಂಗಳಕರ ಮುಂಜಾನೆ ಅಥವಾ ಉತ್ತಮ ಬೆಳಿಗ್ಗೆ ಎಂದರ್ಥ. ಇದು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರನನ್ನು ನಿದ್ರೆಯಿಂದ ಎಬ್ಬಿಸುವ ಪ್ರಾರ್ಥನೆಯಾಗಿದೆ. ಪ್ರತಿದಿನ ಸುಪ್ರಭಾತವನ್ನು ಕೇಳುವುದರಿಂದ ಮನೆಯಲ್ಲಿ ಶಾಂತಿ ನೆಲೆಸುತ್ತದೆ. ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ದೂರವಾಗಿ ಸಂಪತ್ತು ಮತ್ತು ಸಮೃದ್ಧಿ ಹೆಚ್ಚುತ್ತದೆ. ಹರಿ ಓಂ. ಶ್ರೀ ವೆಂಕಟೇಶ ಸುಪ್ರಭಾತ. ಕೌಸಲ್ಯಾ ಸುಪ್ರಜಾ ರಾಮ ಪೂರ್ವ ಸಂಧ್ಯಾ ಪ್ರವರ್ತತೆ. ಉತ್ತಿಷ್ಠ ನರಶಾರ್ದೂಲ ಕರ್ತವ್ಯಂ ದೈವಮಾನ್ಹಿಕಂ. ಉತ್ತಿಷ್ಠ ಉತ್ತಿಷ್ಠ ಗೋವಿಂದ ಉತ್ತಿಷ್ಠ ಗರುಡಧ್ವಜ. ಉತ್ತಿಷ್ಠ ಕಮಲಾಕಾಂತ ತ್ರೈಲೋಕ್ಯಂ ಮಂಗಲಂ ಕುರು. ಮಾತಃ ಸಮಸ್ತ ಜಗತಾಂ ಮಧುಕೈಟಭಾರೇ. ವಕ್ಷೋ ವಿಹಾರಿಣಿ ಮನೋಹರ ದಿವ್ಯಮೂರ್ತೆ. ಶ್ರೀ ಸ್ವಾಮಿನಿ ಶ್ರಿತ ಜನಪ್ರಿಯ ದಾನಶೀಲೆ. ಶ್ರೀ ವೆಂಕಟೇಶ ದಯಿತೆ ತವ ಸುಪ್ರಭಾತಂ. ತವ ಸುಪ್ರಭಾತಮರವಿಂದಲೋಚನೆ. ಭವತು ಪ್ರಸನ್ನ ಮುಖಚಂದ್ರಮಂಡಲೇ. ವಿಧಿಶಂಕರೇಂದ್ರ ವನಿತಾಭಿದರ್ಚಿತೆ. ವೃಷಶೈಲನಾಥ ದಯಿತೆ ದಯಾನಿದೇ. ಅತ್ರ್ಯಾದಿ ಸಪ್ತ ಋಷಯಃ ಸमुपास्य ಸಂಧ್ಯಾಂ. ಆಕಾಶ ಸಿಂಧು ಕಮಲಾನಿ ಮನೋಹರಾಣಿ. ಆದಾಯ ಪಾದಯುಗಮರ್ಚಯಿತುಂ ಪ್ರಪನ್ನಾಃ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಪಂಚಾನನಾಬ್ಜ ಭವ ಷಣ್ಮುಖ ವಾಸವಾದ್ಯಾಃ. ತ್ರೈವಿಕ್ರಮಾದಿಚರಿತಂ ವಿಬುಧಾಸ್ತುವಂತಿ. ಭಾಷಾಪತಿ ಪಠತಿ ವಾಸರ ಶುದ್ಧಿಮಾರಾತ್. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಈಷತ್ ಪ್ರಫುಲ್ಲ ಸರಸೀರುಹನಾರಿಕೇಲ ಕೂಗದ್ರುಮಾದಿ ಸುಮನೋಹರ ಪಾಲಿಕಾನಾಂ. ಆವಾತಿ ಮಂದಮನಿಲಃ ಸಹ ದಿವ್ಯಗಂಧೈಃ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಉನ್ಮೀಲ್ಯ ನೇತ್ರಯುಗಮುತ್ತಮ ಪಂಜರಸ್ಥಾಃ. ಪಾತ್ರಾವಶಿಷ್ಟ ಕದಲೀಫಲಪಾಯಸಾನಿ. ಭುಕ್ತ್ವಾ ಸಲೀಲಮಥ ಕೇಲಿಶುಕಾಃ ಪಟಂತಿ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ತಂತ್ರೀ ಪ್ರಕರ್ಷ ಮಧುರಸ್ವನಯಾ ವಿಪಂಚ್ಯಾ. ಗಾಯತ್ಯನಂತಚರಿತಂ ತವ ನಾರದೋಪಿ. ಭಾಷಾ ಸಮಗ್ರಮಸತ್ಕೃತ್ಕರ ಚಾರರಮ್ಯಂ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಭೃಂಗಾವಲೀ ಚ ಮಕರಂದರಸಾನುವಿದ್ಧಾ. ಝಂಕಾರಗೀತನಿನದೈಃ ಸಹ ಸೇವನಾಯ. ನಿರ್ಯಾತ್ಯುಪಾತ್ಯ ಸರಸೀ ಕಮಲೋದರೇಭ್ಯಃ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಯೋಷಾಗಣೇನ ವರದಧ್ನಿ ವಿಮತ್ಯಮಾನೆ. ಘೋಷಾಲಯೇಷು ದಧಿಮಂತನ ತೀವ್ರಘೋಷಾಃ. ರೋಷಾತ್ ಕಲಿಂ ವಿದಧತೆ ಕಕುಭಶ್ಚ ಕುಂಭಾಃ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಪದ್ಮೇಶ ಮಿತ್ರ ಶತಪತ್ರ ಗತಾಲಿವರ್ಗಾಃ. ಹರ್ತುಂ ಶ್ರಿಯಂ ಕುವಲಯಸ್ಯ ನಿಜಾಂಗಲಕ್ಷ್ಮ್ಯಾ. ಭೇರಿ ನಿನಾದಮಿವ ಬಿಭ್ರತಿ ತೀವ್ರನಾದಂ. ಶೇಷಾದ್ರಿಶೇಖರ ವಿಭೋ ತವ ಸುಪ್ರಭಾತಂ. ಶ್ರೀಮನ್ನಭೀಷ್ಟವರದಾ ಕಿಲ ಲೋಕಬಂಧೋ. ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಜಗದೇಕ ದಯೈಕ ಸಿಂಧೋ. ಶ್ರೀದೇವತಾ ಗೃಹ ಭುಜಾಂತರ ದಿವ್ಯಮೂರ್ತೆ. ಶ್ರೀ ವೆಂಕಟಾಚಲಪತೆ ತವ ಸುಪ್ರಭಾತಂ. ಶ್ರೀ ಸ್ವಾಮಿ ಪುಷ್ಕರಣಿಕಾ ಪ್ಲವ ನಿರ್ಮಲಾಂಗಾಃ. ಶ್ರೇಯೋರ್ಥಿನೋ ಹರವಿರಂಚ ಸನಂದನಾದ್ಯಾಃ. ದ್ವಾರೇ ವಸಂತಿ ವರವೇತ್ರ ಹತೋತ್ತಮಾಂಗಾಃ. श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रि नारायणाद्रिऋषभाद्रिरुषादिमुख्याम् आख्यां त्वदीयवसतेरनिशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवाः पराशिव सुरेश कृशानुधर्म रक्षोऽम्भुनाथ पवमान धनादिनाथाः बद्धाञ्जलि प्रविलसन्निजशीशदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। घाटीषु ते विहगराज मृगाधिराज नागाधिराज गजराज हयादिराजाः स्वस्वाधिकारमहिमाधिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पति काव्यसौरि स्वर्भानुकेतु दिविषत्परिषत्प्रधानाः त्वद्दासदासचर मावदिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निजान्तरङ्गाः कल्पागमाकलनया कुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां श्रयन्तः मर्त्या मनुष्य भुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवाधिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणि श्रीवत्सचिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुहकुट्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमटखोल नृसिंहवर्णिं स्वामिन् परश्वत तपोधन रामचन्द्र शेषांश राम यदुनन्दन कल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गघनसार सुगन्धितीर्थं दिव्यं वियत्सरिति हेमघटेषु पूर्णं धृत्वाद्य वैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकचानि सरोरुहाणि सम्पूरयन्ति निनदैककुभो विहङ्गाः श्रीवैष्णवा सततमर्तितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कट सुप्रभातम्। ब्रह्मादयः सुरवरः समहर्षयस्ते सन्तः सनन्दनमुखास्त्वतयोगिवर्याः धामान्तिके तव हि मङ्गलवस्तु हस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैकसिन्धो संसारसागर समुद्धरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवास निरवद्य गुणैक सिन्धो संसार सागर समुत्तरणैक सेतो वेदान्त वेद्य निज वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते।